श्री द्वादशार्या सूर्यस्तुति। उद्यन्नद्य विवस्वानारोहनुत्तरां दिवं देवः हृद्रोगं मम सूर्यो हरिमाणं चाशु नाशयतु। निमिषार्धेनैकेन द्वे च शते द्वे सहस्रे द्वे क्रममाणयोजनानां नमोऽस्तु ते नलिननाथाय। कर्मज्ञानकदशकं मनश्च जीव इति विश्वसर्गाय। द्वादशदायो विचरति सद्वादशमूर्तिरस्तु मेदया। त्वं हि यजुरुक्सामः त्वमागमस्त्वं वषट्कारः त्वं विश्वं त्वं हंसः त्वं भानो परमहंसश्च। शिवरूपात् ज्ञानमहं तत्त्वमुक्तिं जनार्दनाकारात्। शिखिरूपाद्वैश्वर्यं त्वत्तश्चारोग्यमिच्छामि। त्वचिदोषा दृशिदोषः हृदि दोषा येऽखिलेन्द्रियजदोषः तान् पूषा हतदोषः किञ्चिद्रोषाग्निना दहतु। धर्मार्थकाममोक्षप्रतिरोधानुग्रतापवेगकरान् बन्दीकृतेन्द्रियगणान् गदान् विखण्डयतु चण्डांशुः। येन विनेदं तिमिरं जगद्देत्यग्रसति चरमचरमखिलं। द्रुतबोधं तं नलिनीभर्तारं हर्तारमापदामीडे। यस्य सहस्राभिशोरभीशूलेषु हिमांशुबिम्बगतः भासयति नक्तमखिलं भेदयतु विपद्गणानरुणः। तिमिरमिव नेत्रतिमिरं पटलमिवाशेषरोगापटलं नः। काशमीवाधिनिकायं कालपितारोगयुक्ततां हरतात्। वाताश्मरीगदाश्रस्त्वदोषमहोदरप्रमेहांश्च ग्रहणी भगन्धराख्या महतीं स्त्वं मेरुजोहंसि। त्वं माता त्वं शरणं त्वं धाता त्वं धनं त्वमाचार्यः। त्वं त्राता त्वं हर्ता विपदामर्कप्रसीद मम भानो। इत्यार्याद्वादशकं साम्बस्य पुरो नभः स्थलात् पतितं। पठतां भाग्यसमृद्धिः समस्तरोगक्षयश्च स्यात्। इति श्री सांबकृत श्री द्वादशार्या सूर्यस्तुतिः।